विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। व्यासं वसिष्ठनप्तारं शक्ते पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसार बन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे सच्चिदानन्दरूपाय कृष्णाय कृष्णकारिणे नमो वेदान्तवेद्याय गुरवे बुद्धिसाक्षिणे कृष्णद्वैपायनं व्यासं सर्वलोकहिते रतं वेदाब्जभास्करं वन्दे शमादिनिलयं मुनिं। सहस्रमूर्ते पुरुषोत्तमस्य सहस्रनेत्राननपादबाहो सहस्रनाम्नां स्तवनं प्रशस्तं निरुच्यते जन्मजरादिशान्ते। श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरशान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वापेकं परायणं तुमन्तः कं कमच्छन्तः प्रार्थयेन्मानवा शुभं। को धर्म सर्वधर्माणां धर्मोऽधिगतमो मतः यद्भक्त्या पुण्यैकाक्षते जन्तुः जन्म संसारबन्धनात्। श्रीभीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं पुरुषं नाम सहस्रेण पुरुषस्तततोऽस्थितः तमेव चाश्रयं नित्यं भक्ता पुरुषमव्ययं ध्यायन् सुवन्नमस्तं च यजमानस्य एव च। अनादिनिरतं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं सुरं नित्यं सर्वदुःखादिको भवेत्। ब्रह्मज्ञं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिगतमो मतः यद्भक्त्या पुण्डरीकाक्षो सदैव नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यो परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो अव्ययः यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् च प्रलयं याति पुनरेव
गीतानि तानि वर्षाणि भूतये विष्णुर्नाम सहस्रस्य वेदव्यासो महामुनिः छन्दो अनुष्टप्तता देवो भगवान् देवकीसुतः अमृतां शाश्वतो बीजं शक्तिर्देवकी नन्दनः त्रिसामा हृदयं
Very good children.